नमस्सर्वेभ्यः सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे ताळवाद्यविधिः नाम 31तम अध्यायस्य द्वितीयभागं शृणुमः। आसारितानां संयोगो वर्धमानकमुच्यते, उत्पत्तिं लक्षणं चास्य गततो मे निबोधत। निहत्य दानवं घोरं रुद्रेणामिततेजसा, नृत्तमुत्पादितं पूर्वं चित्रं ताण्डवसंज्ञितम्। अथ भूतगणैः सर्वैस्तस्मिन् काले महात्मभिः, वर्धमानमिदं दृष्टं पिण्डे बन्धैर्विभूषितम्। परितुष्टश्च तद्दृष्ट्वा सपत्नीको वृषध्वजः, प्रददौ च वरं श्रेष्ठं सह देवगणाधिपैः। लक्ष्यलक्षणसम्पत्त्या मार्गयुक्तिविधिक्रमैः, वर्धमानप्रयोक्तारो यास्यन्ति शिवगोचरम्। एवमेतन्मया दृष्टं पिण्डे बन्धनिमित्ततः, अधुना तु प्रवक्ष्यामि लक्षणं शृणु तद्विजाः। वृत्तिदक्षिणचित्रेषु मार्गेषु विनियोजितं, द्विविधं वर्धमानं स्यात् स्वप्रमाणविनिर्मितम्। अतालं च सतालं च वर्धमानं द्विधा स्मृतं, चतस्रः कण्डिकाश्चैवं तावन्द्यासारितानि तु। ध्रुवकेन कलाभिस्तु कण्डिकादेव कल्पिताः, वर्धमानशरीरे तु क्रियते मार्गयोजना। आद्या नवकला तु स्यादष्टाभिस्तत्परा स्मृता, दशषट् च तथा चैव तृतीया कण्डिकेष्यते। चतुर्थी कण्डिका चैव त्वात्रिंशत्तु कला स्मृताः, कलाभिरेवं निर्दिष्टा कण्डिका वर्धमानके। केवलं मार्गसम्भूतास्तालयोगाङ्गवर्जिताः, एकद्वित्रिचतुर्योगात् ताभिरासारितानि तु। वर्धमाने प्रसूयन्ते मार्गतालाङ्गयोगतः, प्रथमां कण्डिकां कृत्वा बालतालप्रयोजिताम्। अन्तिमार्थकलाहीनं कुर्यादेवं कनिष्ठकम्। द्वितीयां कण्डिकां कृत्वा प्रथमा सकला यदि योज्यते पूर्वतालेन, तदा तत्स्यात् लयान्तरम्। वर्धमानं विना चित्रे न हि वृत्तौ लयान्तरम्, बहिर्वा वर्धमाने वा कनिष्ठं न हि दक्षिणे। द्विगुणाक्षरसंयोगादन्यमार्गनियोजनात्, नृत्तकालविशेषाच्च बालादन्यल्लयान्तरम्। तृतीया च द्वितीया च प्रथमा चैव तत्कला, द्विकलं योगमाश्रित्य मध्यमासारितं तु तत्। चतुर्थीमादितः कृत्वा चतस्रः कण्डिका यदा, चतुष्कले नियोज्यन्ते ज्येष्ठमासारितं तु तत्। प्रयोगस्तु यदा त्वेषां पिण्डे बन्धैर्विकल्प्यते, प्रत्येकं ह्यङ्गविन्यासस्तदा तेषां पृथक् पृथक्। मुखं प्रतिमुखं चैव देहः संहरणं तथा, अङ्गान्येतानि चत्वारि सर्वेष्वासारितेषु च। उपोहनं मुखं तेषां युग्मं प्रतिमुखं भवेत्, ओजःशरीरसंहारावयमङ्गविधिक्रमः। इत्येवं चतुरङ्गानि ज्ञेयान्यासारितानि तु। चतुरासारितैर्बद्धं विज्ञेयं वर्धमानकं, वर्णताललयग्रन्थवाद्याभिनयवर्णनात्, पात्राणां वृद्धियोगाच्च वर्धमानकमुच्यते। वर्धमानशरीरस्य भवेदासारितस्य च, कार्यकारणभावेन परस्परविकल्पनं। यथा वृक्षात् भवेद् बीजं, बीजात् वृक्षस्य सम्भवः, अन्योन्यहेतुसंयोगात् प्रत्येतव्यस्तथेह तु। योगादेककलासूते कनिष्ठकलयान्तरे,
द्विकला मध्यमं चैव ज्येष्ठं चैव चतुष्कला चञ्चत्पुटपरिवर्तः शम्यादद्वौ च पञ्चपाणिकृतौ अन्ते च सन्निपातः पादविधिरयं कनिष्ठस्य अयमेव तालयोगो विशेषसिद्धिश्च पूर्वनिर्दिष्टा भवति हलयान्तरिते शब्दाद्भेदो लयाच्चैव उत्तरतालान् कुर्यात् त्वादौ तिस्रः कलाः परित्यज्य एतत्पादविधानं मध्यमकासादिते प्रोक्तम् ज्येष्ठस्य भवति नियमात् आदावेगा च दुःकला मात्रा मात्रद्वन्द्वयुता स्यात् कृत्वादौ तौ च परिवर्तौ बालं नवकलं येषां न तेषां साधु सम्मतं सन्निपादाङ्गविन्यासो खडेत न हि शास्त्रतः पुनश्चैवाङ्गविन्यासः कलानियमतः कृतः अथ तत्र ताल ध्रुवपातैरेव नियमितोन्मानं तस्य कलामात्राक्षरगुरुलघुवर्णस्थितिं वक्ष्ये ज्येष्ठस्य कला ह्यष्टौ मुखं भवेन्मध्यमस्य सप्तकलं षड्भर्लयान्तरे स्यात् पञ्चैव कला कनिष्ठस्य आदावन्ते गुरूणि मध्ये लघूनि बालतः प्रभृति अष्टौ द्वादश षोडश विंशतिरपि चाक्षराणि स्युः आसारितोपवहनेष्वादावासारणानि युक्तानि तान्यक्षराणि वक्ष्ये यानि पुरा ब्रह्मगीतानि छण्डुं जगति पदिगिनिगि छण्डुं प्रथमे लयान्तरे चापि तितिचलकुचच्छलमध्ये तितिकुचवृद्धं भवेज्येष्ठे इत्यक्षरपतनकला गुरुलघुवर्णस्थितिविभक्तः आसारितमुखसंज्ञित उपवहनविधिर्विनिर्दिष्टः एवमेतत् सविस्तारं कथितं वर्धमानकम् चत्वारस्तु गणा युग्म ओजे षट्परिकीर्तिताः द्वितीये पञ्चपाणौ तु सार्था षट्परिकीर्तिताः कनीय एवं कर्तव्यम् अक्षरैस्तालमानतः यथा देवं देवे संस्तुतनमितं दैत्यैर्यक्षैर्नागैः पितृभिः प्रणिमितचरणं त्रैलोक्यहेतुमीशं रुद्रं शरणमहमुपगतः अष्टावेव गणाः कार्याः पूर्वताले यथाविधि द्वादशैव तु कर्तव्याः षट्पिता पुत्रके गणाः अर्थत्रयोदशगणास्तृतीये वस्तु संज्ञके एवमक्षरविन्यासो मध्यमासारिते स्मृतः यथा भूताधिपतिं भगनेत्रहरं देवैर्वन्द्यं सुरमखमथनं रौद्रं भयदं गजचर्मपडं शम्भुं त्र्यक्षं ज्वलननिभजडं भुजगपरिकरं त्रिदशगणवरं दैत्यैर्नित्यं अमरपतिनमितमभिमतसुखदं शरणं सुरनुतचरणम् अहमुपगतः कार्या षोडशयुग्माख्ये ताले तु प्रथमे गणाः चतुर्विंशतिरोजाख्ये द्वितीये वस्तु संज्ञके चतुर्विंशतिरर्थं च तृतीये वस्तु संज्ञके ज्येष्ठेभ्यासारिते कार्य एवम् अक्षरसञ्जयः यथा अमर
प्रवरमदनां गहरं भुवनेगनाथभमयप्रदं त्रिपुरनाशकरं देवं तमहं प्रणतसुरपितृगणनतचरणम् पृथिवी सलिलं ज्वलनपवनः सूर्यश्चन्द्रे यजमानोऽप्योमाख्यः कायामुनिभित्यस्य प्रोक्तास्त्रैलोक्यगुरुं तमचिन्त्यमचं विद्यानिलयं भैररूपं खड्वाङ्गकपालधरम् स्थित्युत्पत्तिप्रलयनिमाप्तं चन्द्रार्थधरं तिलकार्थधरं मुण्डार्थधरं चशनार्थधरं बहुभिर्वकृतैः विविधैर्विकटैर्विमुखैरपि तैः प्रमथैः परिवृतमहमीशं सुखदं सततं प्रणतः। आसारितानां सर्वेषां त्रयो भेदाः प्रकीर्तिताः यथाक्षरं द्विसङ्ख्यातं त्रिसङ्ख्यातं अथापि च। यथाक्षरं तालच्छेदाद्विगुणितैः समवर्णैर्गणैः कृतम् अनिवृत्ताक्षरपदैर्यथाक्षरमिति स्मृतम्। द्विसङ्ख्यातम् निवृत्त्या यत्समायुक्तं द्विसङ्ख्यातं तदुच्यते। त्रिसङ्ख्यातम् निवृत्तिद्वयसंयुक्तं त्रिसङ्ख्यातमपीष्यते। चतुष्कादौ चतुर्मात्रा यथोक्तगुरुलाघवाः यथा योगं गणाः कार्या गीतोश्वासारितेषु च। अक्षरैर्या चतुर्मात्रा द्विमात्रा वर्णतस्तु सा चित्रे कला बुद्धिर्ज्ञेया वृत्तौ सा द्विगुणा स्मृता। वृत्तौ या वर्णमात्राभिश्चतुर्मात्रा प्रकीर्तिता द्विगुणा दक्षिणे सा तु कला ज्ञेया प्रयोक्तृभिः। न मार्गभेदोऽक्षरेषु कश्चिदप्युपपद्यते वर्णमात्रा द्विगुणना वर्णभेदः प्रकीर्तितः। यथाक्षरेषु भूयिष्ठं गीतेष्वासारितेषु च विधिरेष समुद्दिष्टो वर्णतालसमाश्रयः। द्विसङ्ख्याते निवृत्तिस्तु कार्यायस्यार्थयोगतः द्विसङ्ख्यातार्थयोगेन त्रिसङ्ख्यातेऽपि चेष्यते। न चित्रे द्वित्रिसङ्ख्यातं कदाचिदपि योजयेत् न च वृत्तौ त्रिसङ्ख्यातं गीतेष्वासारितेषु च। त्रिसङ्ख्यातं दक्षिणे स्याद्द्विसङ्ख्यातं च वार्तिके चित्रे यथाक्षरं प्रोक्तम् इति मार्गविनिश्चयः। दक्षिणेनैव गत्वादौ निवृत्तौ वृत्तिवत् व्रजेत् चित्रवच्च यथा न्यायं त्रिसङ्ख्याते विधिस्मृतः। अनेनैव विधानेन द्विसङ्ख्यातमपीष्यते वृत्तौ वा दक्षिणे वापि प्रयोगस्य सदैव तु वस्त्वादौ वस्तुमध्ये वा वस्त्वन्ते वा निवृत्तयः प्रयोक्तव्या बुद्धिर्नित्यं विजार्याङ्गबलाबलम्। निवृत्तौ तु कला न्यूना यदा वस्तुवशात् भवेत् आकलापतनात् तस्या वर्णाः कार्यो निवृत्तिमान् वर्णालङ्कारसौभाग्यं विच्छेदं करणस्य च। सत्त्वादीनां प्रयोगश्च निवृत्तीनां प्रयोजनं वर्णतालाक्षराणां तु संयोगोऽयं मया स्मृतः। आसारितेषु गीतेषु वर्धमानेषु चैव हि इति भारतीये नाट्यशास्त्रे
तालवाद्यविधिः नाम 31तम अध्यायस्य द्वितीयभागः समाप्तः। धन्यवादः।